तोय अन्तराय शवह्य अलक्ष्मी उपैतु मां देवसखः कीर्तिश्च मणिनाथः प्रादुर्भूतोऽष्टिरास्तेऽस्मै कीर्तिमित्यं ददातु मे शुक्तिवासां रञ्ज्येष्ठामलक्षिन्नाशयाम्यहो कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले माता। ఓడి బియ్యం పోయరే, నగుమోము నారాయణికి ఇవ్వరే, మంగళ హారతులు ఇవ్వరే, కర్పూర హారతులు. दिगम्बरायां दिगम्बराय नमः शिवायै च नमः शिवाय नमः शिवायै च नमः शिवाय अधिपतये नमः। कर्पूरमङ्गलनीराञ्जनदीपां सन्दर्शयामि। विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्। महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्। అందరనండి. మంత్రహీనం క్రియాహీనం భక్తిహీనం జనార్దన యతపూజితం మయా దేవ పరిపూర్ణం తదస్తు మే, పరిపూర్ణం తదాస్తు మే నమః. లక్ష్మీదేవి దగ్గర వేసి నమస్కారం చేసుకోండి. అందరు కూడా మీ దగ్గర ఉన్నటువంటి అమ్మవారి దగ్గర అక్షంతలు వేయండి. అక్షంతలు వేసినాక మళ్ళా చేతుల అక్షంతలు పట్టుకోండి. రెండే అక్షంతలు అనండి. అనయ ధ్యాన ఆవాహన ఆది మహాలక్ష్మి దేవి పూజన మహాలక్ష్మి.